श्री एकश्लोकी नवग्रह स्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रह स्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रह स्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रह स्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रह स्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रह स्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रह स्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रह स्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रह स्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रह स्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडी मर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रह स्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः। पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं। भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं। भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं। भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं। भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं। भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं। भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं। भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं। भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं। भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं। भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं। कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं। ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये। माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले। नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे। श्री एकश्लोकी नवग्रहस्तोत्रम्। आधारे प्रथमे सहस्रकिरणं ताराधवं स्वाश्रये माहेयं मणिपूरके हृदि बुधं कण्ठे च वाचस्पतिं भ्रूमध्ये भृगुनन्दनं दिनमणेः पुत्रं त्रिकूटस्थले नाडीमर्मसुराहुकेतुगुलिकान् नित्यं नमाम्यायुषे।